नारायणाय स्वाहा माधवाय स्वाहा ओम श्री गुरुभ्यो नमः। हरि ओम। गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्परान् शृण्वन्नोतिभिस्सीदसादनम् श्री महागणाधिपतये नमः। प्रणो देवी सरस्वती वाजयतिर्वाजनेवती धीनामवित्रीवतु श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरि ओम। आगमार्थं देवानां गमनार्थं दर्शनं पुरगंधाराधनं कृत्वा तत्देवताह्वाननाञ्चरम् कारिम्या अच्युताय नमः आनन्दाय नमः गोविन्दाय नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः। ओं भूः ओं भुवः ओं स्वः ओं महः ओं जनः ओं तपः ओं सत्यं ओं तत्सवितुर्वरेण्यं भर्गोदेवस्मिः धियो यो ओमा भोज्योतिरसमृतं ब्रह्म भूर्भुवस्सुवरों शुभाभ्यां शुभे शोभने मुहूर्ते श्री महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयवरार्धे श्री श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य आग्नेयप्रदेशे कृष्णाकावेर्योः मध्यप्रदेशे समस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमान व्यावहारिकतान्त्रमाणेन प्रभावादि संवत्सराणां मध्ये श्री क्रोधनाम संवत्सरे दक्षिणागिने शरदृतौ कार्तीक मासे बहुलपक्षे अद्य अमावास्यां शुभतिथौ वासरः वासरस्तु भानुवासरयुक्तायां शुभनक्षत्र शुभयोग अनुराधा नक्षत्रयुक्तायां शुभयोग शुभकरण एवं गुणां विशेषण विशिष्टायाम् अस्यां शुभतिथौ यजमानस्य गोत्रोद्भवस्य धनंजय गोत्रोद्भवस्य लोकेश्वर वर्मणोधेस्य धर्मकान्तायाः उषा नामधेवत्याः यजमानस्य पुत्रस्य राधाकृष्ण वर्मणोधेस्य वधूः प्रवళिका नामधेवत्याः सह कुटुम्बानां पशुपति गोत्रोद्भवस्य राजा नरेन नामधेस्य यामिनी वर्मा नामधेवत्याः आदित्य वर्मा नामधेस्य रामलक्ष्मी नामधेस्य सह कुटुम्बानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्धि अर्थम धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम इष्ट काम्यार्थ फल सिद्ध्यर्थम मनोवांछा फल सिद्ध्यर्थम मम वृत्ति उद्योग व्यापार व्यवसाय क्षेत्रेषु दिन उन्नत पदवी प्राप्ति सिद्ध्यर्थम मम आदित्यादि नवग्रह देवता संपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थम मम इष्टदेवता कुलदेवता संपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थम धन्वंतरि महाविष्णु प्रसाद सिद्धिद्वारा आरोग्य दृढ़गात्रता सिद्ध्यर्थम मम सकलविध दोष पाप परिहार सिद्ध्यर्थम नित्य होम अंगत्वेन महागणपति पूजा करिष्ये तदंग मंडप आराधनम करिष्ये तदंग गणपति होम नवग्रह होम सुदर्शन नारसिंह होम लक्ष्मी कुबेर होम तदंग धन्वंतरि महाविष्णु होमांच करिष्ये।
द्रव्य तरंगा कलशाराधनं करिष्ये कलशं गन्धपुष्पाख्यैरभ्यर्च ॐ गंगे जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु ॐ ब्रह्मजज्ञानं प्रथमं पुरस्तात् विजयपदस्सृजवेन आवह सबुद्धिया उपवास्तविष्टास्तुतश्रयोरमसुतश्चुवः आपोवा इदगं सर्वं विश्वा भूतान्याव प्राणावा आवः पदव आपोन्नमापो प्रथमापस्सम्राडापो विराडावस्वराडावश्चन्दाविश्याव अर्जोदेविश्याव अग्निदेविश्याव सत्यमापः सर्वा देवता आपो भूद्भवस्वराम् इमं मे वर्णस्सुदेहमद्यादिमृडया वामवस्किरापिके तत्त्वायामि ब्रह्मणा वृन्दमानस्सुदाशास्त्यैजमानो हविर्भिः अहेणमानो वर्णेह बोध्यर्षं समानायुः प्रमोषेः अस्मिन् कुम्भे सकलतीर्थार्पिणं वरुणं पुण्डरीकाक्षं ध्यायामि आवाहयामि आसनं समर्पयामि सहस्रशीर्षः वृषः सहस्राक्षः सहस्रपाद प्रभूमिं विश्वरूपा अत्यनिष्टदशाङ्गुलं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हिरण्यवर्णां हरिणीं सुवर्णरजतसृजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् अस्मिन् कुम्भे लक्ष्मीनारायणस्वामिन् ध्यायामि अष्टाविंशतिनक्षत्रदेवतानावाहयामि आवयोः लक्ष्मीनारायणाभ्यो नमः आवयोः लक्ष्मीनारायणाभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि नवरत्नखचितसिंहासनार्थम् अर्चनां समर्पयामि आवयोः लक्ष्मीनारायणाभ्यो नमः पादयोः वाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्धात्मनेयं समर्पयामि स्नापयामि स्नानम् आपोहिष्टामयोः महेरणाय चक्षुजे योपश्यपदमोहस्तस्य भार्यदेहनः शरीरोमादरः तस्मारङ्गमामवयस्य क्षया विष्णुवधा आपो जयतादनः शुद्धारकस्नानं समर्पयामि स्नानान्तरं शुद्धात्मनेयं समर्पयामि वस्त्रार्थम् अमिं वस्त्राणि व्यवसावदाधैवोर्चिद्रवन्तमोहदर्गाः अवाचरतमदां श्वस्तेन मित्रावनाशये वस्त्रार्थम् अक्षतां समर्पयामि उपवीतार्थम् अक्षतां समर्पयामि गन्धस्योपरि अलङ्करणार्थं हरिद्रादिकुङ्कुम हरिद्राक्षतां समर्पयामि पुष्पमालिकां समर्पयामि पुष्पैः पूजयामि ओं केशवाय नमः ओं नारायणाय नमः ओं माधवाय नमः ओं गोविन्दाय नमः ओं विष्णवे नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं ऋषिकेशाय नमः ओं पद्मनाभाय नमः दामोदराय नमः ओं संकर्षणाय नमः ओं वासुदेवाय नमः ओं प्रद्युम्नाय नमः ओं अनिरुद्धाय नमः ओं पुरुषोत्तमाय नमः ओं अधोक्षजाय नमः ओं नारसिंहाय नमः ओं अच्युताय नमः ओं जनार्दनाय नमः ओं उपेन्द्राय नमः ओं हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः आवाहि लक्ष्मीनारायणाभ्यो नमः नानाविधपरिमलपत्रपुष्पाक्षरपूजां समर्पयामि नैवेद्यं निवेदयामि आवयोः लक्ष्मीनारायणाभ्यो नमः असुरार्थविधायिते काश्मीरवननिवेदयां नारिकेलमण्डलं कदलीफलं स्वाहा ओं प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये अमृतपानीयं समर्पयामि अमृताभिधामसि उत्तर उपवशं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि पुनः शुद्ध आचमनीयं समर्पयामि मुगे वरिष्ठकर्पूरे एर्नागोल्डेजरं ताम्बूलार्थम् अक्षतां समर्पयामि हिरण्यगर्भाय नमः सुवर्णपुष्पदक्षिणानि समर्पयामि मङ्गलनीराजनं दर्शयामि आवयोः लक्ष्मीनारायणाभ्यो नमः ओम
नीराजनं दर्शयामि नीराजनानन्तरं धारवणीं समर्पयामि रक्षां धारयामि नमस्करोमि जय इंदिरा रमण गोविंद गोविंद ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద समस्त दुर्दक्षय द्वारा श्री परमेश्वर मध्यस्य श्री परमेश्वर प्रीत्यर्थम शुभाभ्यां शुभे शोभने मुहूर्ते श्री महाविष्णुराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयवरार्धे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य आग्नेयप्रदेशे कृष्णाकावेर्योः मध्यप्रदेशे समस्तदेवता ब्राह्मण हरिहर गुरुजनसन्निधौ अस्मिन् वर्तमान व्यावहारिकानुमानेन प्रभावादि षष्टि संवत्सराणां मध्ये तस्य श्री क्रोधनाम संवत्सरे दक्षिणाग्ने शरदृतौ कार्तिकमासे बहुलपक्षे अमावास्यां शुभदिनौ वासरः वासरस्तु भानुवासरयुक्तायाम् अनुराधानक्षत्रयुक्तायां शुभयोगां शुभकरण एवं गुणां विशेषण विशिष्टायाम् अस्यां शुभतिथौ यजमानस्य गोत्रोद्भवस्य धनञ्जय गोत्रोद्भवस्य लोकेश्वरवर्मनामधेयस्य तद्धर्मकान्तायाः उषा नामधेयवत्याः यजमानस्य पुत्रस्य राधाकृष्णवर्मनामधेयस्य तद्धर्मवत्याः प्रवल्लिका नामधेयवत्याः पशुपति गोत्रोद्भवस्य राजा नारायण नामधेयस्य यामिनी वर्मा नामधेयवत्याः आदित्य वर्मा नामधेयस्य यजमानस्य मातुः रामलक्ष्मी नामधेयवत्याः सह कुटुम्बानां आत्रेय गोत्रोद्भवस्य मुरली मोहन राज नामधेयस्य गोपाल कृष्ण नामधेयस्य श्रीनिवास नामधेयस्य यजमानस्य मातुः जयलक्ष्मी नामधेयस्य श्रीनिवास नामधेयस्य राजेंद्र यादव नामधेयस्य सह कुटुम्बानां मार्कंडेय गोत्रोद्भवस्य वरप्रसाद नामधेयस्य सह कुटुम्बानां शंकुपाल गोत्रोद्भवस्य नवमोहन नामधेयस्य सह कुटुम्बानां मिथुनकुल गोत्रोद्भवस्य हस्तानक्षत्रस्य कन्यादासोजातायाः गंगाधर गुप्ता नामधेयस्य सह कुटुम्बानां सर्वेषां भक्तजनानां नाना गोत्राणां नाना नामधेयानां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुर आरोग्य ऐश्वर्यानाम् अभिवृद्ध्यर्थं धर्मार्थकाम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं इष्टकाम्यार्थ सिद्ध्यर्थं मनोवाञ्छा फल सिद्ध्यर्थं ये ग्रहाः अरिष्टस्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यन्तं शुभ एकादशस्थानफलावाप्यर्थं यजमानस्य गृहे अलक्ष्मी निर्गमनद्वारा स्थिरलक्ष्मी नित्यनिवासयोग्यता सिद्ध्यर्थं यजमानस्य इष्टदेवता कुलदेवता सम्पूर्ण अनुग्रह प्रसाद सिद्ध्यर्थं धन्वंतरि महाविष्णु प्रसाद सिद्धि द्वारा आरोग्य दृढ़गात्रता सिद्ध्यर्थं संकल्पित महागणपति हवनाख्यम आदित्यादि नवग्रह हवनाख्यम सुदर्शन नारसिंह हवनाख्यम लक्ष्मी कुबेर हवनाख्यम धन्वंतरि महाविष्णु हवनाख्यम कर्म करिष्ये इति संकल्प्य तरंगा अग्नि प्रार्थनं करिष्ये। ओम चत्वारशृंगात्रयोऽस्ति पादाद्वय शीर्षे सप्तास्तादोऽस्य त्रिधाबुद्धवृभोरवीर्महोरेवमर्त्यागुमावेश यज्ञेश्वरं ध्यायामि सप्तहस्तस्य शृङ्गः सप्तैक्वाद्विशीर्षकः त्रिभात्प्रसन्नवदनः सुखासीरसुदुत्पुरः स्वाहान्तरिक्षे पार्श्वे देवीं वामे सुधार्द्रां बिभ्रद्दक्षिणहस्तैस्तु शक्तिवर्णं सुखं ध्रुवं ताम्रं वामे घृतपात्रं सुधारयन् मेषारूढञ्जरामध्यङ्गोरवर्णं महोदं धूमध्वजं लोहिताख्यं दत्तात् सर्वकामदम् आत्माभिमुखमादीनं ये वञ्जायेत्युदाशनं ये शैलव प्रसादर्वाः पूर्वो हितारस्य गर्भेऽन्तः स विजायमानस्य विश्वमानः प्रत्यन्मुखः स्थितुस्तुतोमुखः ये अग्ने प्राणमुखो देव मम अभिमुखो भव सुमुखो भव सुप्रसन्नो भव वरदो भव यथोक्तव्य हविर्ग्रहाण सोदकेन पाणिना प्रदक्षिणमग्निं परिसमूह्य अग्निबलं अग्नये नमः उतभहाय नमः उताशिने नमः कृष्णपत्मने नमः देवमुखाय नमः सप्तजिह्वाय नमः वैश्वानराय नमः जातवेदसे नमः मध्ये श्री यज्ञपुरुषाय नमः। रागाचतुर्भैः अग्निं परिष्कृणाति प्रोक्षणीं दक्षिणतोर्धाय प्राग्दोयमन्निधाय अग्नो प्रचलभ्य आज्यपात्रं निधाय ओम अग्नेन मुनिस्वा नम्रेण मुनिस्वा सरस्वतेन मुनिस्वा देवसविता प्रसूवा सुष्मा प्रचलभ्य एकं द्वे त्रीणि चत्वारि
वायव्याद् आग्नेयान्तं स्वाहा अग्नय इदन्नमम एकं द्वे त्रीणि चत्वारि नैऋत्याद् ईशानान्तं स्वाहा अग्नय इदन्नमम एकं द्वे त्रीणि चत्वारि उत्तरार्धपूर्वार्धे अग्नये स्वाहा अग्नय इदन्नमम एकं द्वे त्रीणि चत्वारि दक्षिणार्धपूर्वार्धे सोमाय स्वाहा सोमाय नमः एकं द्वे त्रीणि चत्वारि वैश्वानराय लालिलाय धीमहि तन्नो अग्नि प्रचोदयात् स्वाहा मध्ये यज्ञपुरुषाय इदन्नमः ब्रह्मण्डस्ये युग्मपक्षे मुहूर्तः शुभमुहूर्तो अस्तु तरंगा महागणपति हवनाख्यं कर्म करिष्ये ओम गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्परारुष्मन्नोर्विशेषादृक् ओम गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्परारुष्मन्नोर्विशेषादृक् ओम गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्परारुष्मन्नोर्विशेषादृक् ओम गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्परारुष्मन्नोर्विशेषादृक् ओम गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्परारुष्मन्नोर्विशेषादृक् ओम गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्परारुष्मन्नोर्विशेषादृक् ओम गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्परारुष्मन्नोर्विशेषादृक् श्री ह्रीं क्लीं ग्लौं वरवरदरम्य शमानय स्वाहा स्वाहा ह्रीं क्लीं ग्लौं गङ्गणपतये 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 वरवरदरम्य शमानय स्वाहा स्वाहा नमो गणपतये नमः प्रमथपतये नमस्ते स्त्रम्बोदराय ग्रन्थाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा ओम नमो प्राणपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्त्रम्बोदराय ग्रन्थाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा ओम नमो प्राणपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्त्रम्बोदराय ग्रन्थाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो गणपतये नमः प्रमथपतये नमस्ते स्त्रम्बोदराय ग्रन्थाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा तन्नो नन्दी प्रचोदयात् स्वाहा एकदन्ताय धीमहि तन्नो नन्दी प्रचोदयात् स्वाहा एकदन्ताय वक्रतुण्डाय धीमहि तन्नो नन्दी प्रचोदयात् स्वाहा एकदन्ताय वक्रतुण्डाय धीमहि तन्नो नन्दी प्रचोदयात् स्वाहा तन्नो नन्दी प्रचोदयात् स्वाहा तन्नो नन्दी प्रचोदयात् स्वाहा महागणाधिपतये नमः महागणपति अनुग्रह प्रसाद सिद्धिरस्तु तदास्तु आसतेन वर्तमानो निवेशेन नमदमर्त्यञ्चरणेर्ददार्थेन देवो यद्भुवनापश्यन्तु स्वाहा ओम आसत्येन वर्तमानो निवेशेन नमदमर्त्यञ्च हिरण्येर्ददार्थेन देवो यद्भुवनापश्यन्तु स्वाहा आसत्येन वर्तमानो निवेशेन नमदमर्त्यञ्च हिरण्येर्ददार्थेन देवो यद्भुवनापश्यन्तु स्वाहा आसत्येन वर्तमानो निवेशेन नमदमर्त्यञ्च हिरण्येर्ददार्थेन देवो यद्भुवनापश्यन्तु स्वाहा आसत्येन वर्तमानो निवेशेन नमदमर्त्यञ्च हिरण्येर्ददार्थेन
सेना देवो याद्भवनावश्यन् स्वाहा ओम आसत्यनंद वर्तमानो निवेशकन् नमतमत्यं जाहिरण्येन ददार्थेन देवो याद्भवनावश्यन् स्वाहा आसत्यनंद वर्तमानो निवेशकन् नमतमत्यं जाहिरण्येन ददार्थेन देवो याद्भवनावश्यन् स्वाहा आसत्यनंद वर्तमानो निवेशकन् नमतमत्यं जाहिरण्येन ददार्थेन देवो याद्भवनावश्यन् स्वाहा वर्तमानो निवेशकन् नमतमत्यं जाहिरण्येन ददार्थेन देवो याद्भवनावश्यन् स्वाहा अग्निवरं प्रणीमहे होदारं विश्ववेदम् अस्य एकसूक्तः स्वाहा रुद्राय प्रजाय मेढुचमागिरम्यते वोचे वसन्तमगुंसे स्वाहा देवता प्रत्यदेवता सहित सूर्यग्रहानुकूलिता फलसिद्धिरस्तु ओम आप्याय सुसमेत चंद्राय नमः आप्याय सुसमेत विश्वस्वमुष्टिं भवापादिस्करङ्गधे स्वाहा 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 विश्वस्वमुष्टिं भवापादिस्करङ्गधे स्वाहा अप्सुमेधमो अब्रवीनन्दर विश्वान् भेषजा अग्निं च विश्वं भवमावश्य विश्वभेषजी स्वाहा गौरीमायर्लाण्डक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी भूषि सहस्राचरापरमेभ्यो मन स्वाहा देवता प्रत्यदेवता सहित चन्द्रग्रहानुकूलिता फलसिद्धिरथास्तु अंगारकाय नमः ओम अग्निर्मोर्धारवकगुत्तरिः पृथिव्यायम् अपागुरेदागुं सिन्मरि स्वाहा अंगारकाय नमः अग्निर्मोर्धारवकगुत्तरिः पृथिव्यायम् अपागुरेदागुं सिन्मरि स्वाहा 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 ज्ञानामणि भगवान् किराणव्याशिनी यच्छानशर्मदप्रथा स्वाहा क्षेत्रस्य वजना वेगो हृदयेनेव दयांसि कामस्वं बोधयित्वादनो मलादिदृशे स्वाहा देवता प्रत्यदेवता सहित अंगारकग्रहानुकूलिता फलसिद्धिरस्तु उद्भोज्य स्वाग्ने पदजाह्यानुष्ठावर्ते समुदयधामहिंजा पुनः मन्वारागं सहिपेन्द्वे रक्त स्वाहा उद्भोज्य स्वाग्ने पदजाह्यानुष्ठावर्ते समुदयधामहिंजा पुनः मन्वारागं सहिपेन्द्वे रक्त स्वाहा उद्भोज्य स्वाग्ने पदजाह्यानुष्ठावर्ते समुदयधामहिंजा पुनः मन्वारागं सहिपेन्द्वे रक्त स्वाहा उद्भोज्य स्वाग्ने पदजाह्यानुष्ठावर्ते समुदयधामहिंजा पुनः मन्वारागं सहिपेन्द्वे रक्त स्वाहा स्वाज्ञाप्तजाह्यानुष्ठावर्ते समुदयधामहिंजा पुनः मन्वारागं सहिपेन्द्वे रक्त स्वाहा उद्भोज्य स्वाज्ञाप्तजाह्यानुष्ठावर्ते समुदयधामहिंजा पुनः मन्वारागं सहिपेन्द्वे रक्त स्वाहा उद्भोज्य स्वाज्ञाप्तजाह्यानुष्ठावर्ते समुदयधामहिंजा पुनः मन्वारागं सहिपेन्द्वे रक्त स्वाहा उद्भोज्य स्वाज्ञाप्तजाह्यानुष्ठावर्ते समुदयधामहिंजा पुनः मन्वारागं सहिपेन्द्वे रक्त स्वाहा अनुष्ठावर्ते समुदयधामहिंजा पुनः मन्वारागं सहिपेन्द्वे रक्त स्वाहा इदं विष्णुर्विचक्रमे त्रयधारजयपदं नमो नमस्ते भागवतुरे स्वाहा सहस्राक्ष सहस्रपाद भूमिं विष्णुरोक्ताच्य दशदशाङ्गुलक स्वाहा नारायणाय नमः सेजमानस्य देवता प्रत्यदेवता सहित बुधग्रहानुकूलिता फलसिद्धिरस्तु तथास्तु बृहस्पतये नमः ओम बृहस्पते अदे दर्योरः आदिमद्विभादिकवचनेषु यद्देदगच्छवधर्तपदादस्मान् द्रवणन्ते स्वाहा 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 बृहस्पते अदे दर्योरः मद्विभादिकवचनेषु यद्दीर्घ धर्तपदादस्मान् द्रवणन्ते स्वाहा
बृहस्पतिर्गे दर्योरः आद्यमद्विभारिकं वज्रेषु यद्दीर्घयत्तवधर्तपदादस्मान् द्रोणञ्जयत् स्वाहा बृहस्पतिर्गे दर्योरः आद्यमद्विभारिकं वज्रेषु यद्दीर्घयत्तवधर्तपदादस्मान् द्रोणञ्जयत् स्वाहा बृहस्पतिर्गे दर्योरः आद्यमद्विभारिकं वज्रेषु यद्दीर्घयत्तवधर्तपदादस्मान् द्रोणञ्जयत् स्वाहा बृहस्पतिर्गे दर्योरः आद्यमद्विभारिकं वज्रेषु यद्दीर्घयत्तवधर्तपदादस्मान् द्रोणञ्जयत् स्वाहा बृहस्पतिर्गे दर्योरः आद्यमद्विभारिकं वज्रेषु यद्दीर्घयत्तवधर्तपदादस्मान् द्रोणञ्जयत् स्वाहा ब्रह्मज्ञानं प्रथमं प्रस्ताद्यते मधुस्तुर्जोवेनावः सबुद्धिया वास्तु विश्वासरश्रयोर्वदश्चो स्वाहा इन्द्रं वा विश्वरस्पर हवामहे जनेभ्यः अस्माकमस्तु केवल स्वाहा बृहस्पति ग्रहानुकूलता फलसिद्धिरस्तु शुक्राय ओम शुक्लंते अन्यद्वंते अन्यद्शिरोभे हनि ज्योतिवासी विश्वाहि मायावृत्रावो भद्रादे भुजन्हेराद्रस्तु स्वाहा शुक्लंते अन्यद्वंते अन्यद्शिरोभे हनि ज्योतिवासी विश्वाहि मायावृत्रावो भद्रादे भुजन्हेराद्रस्तु स्वाहा शुक्लंते अन्यद्वंते अन्यद्शिरोभे हनि ज्योतिवासी विश्वाहि मायावृत्रावो भद्रादे भुजन्हेराद्रस्तु स्वाहा शुक्लंते अन्यद्वंते अन्यद्शिरोभे हनि ज्योतिवासी विश्वाहि मायावृत्रावो भद्रादे भुजन्हेराद्रस्तु स्वाहा शुक्लंते अन्यद्वंते अन्यद्विजरूपे हनि ज्योतिवासी विश्वाहि मायावृत्रावो भद्रादे भुजन्हेराद्रस्तु स्वाहा शुक्लंते अन्यद्वंते अन्यद्विजरूपे हनि ज्योतिवासी विश्वाहि मायावृत्रावो भद्रादे भुजन्हेराद्रस्तु स्वाहा शुक्लंते अन्यद्वंते अन्यद्विजरूपे हनि ज्योतिवासी विश्वाहि मायावृत्रावो भद्रादे भुजन्हेराद्रस्तु स्वाहा शुक्लंते अन्यद्वंते अन्यद्विजरूपे हनि ज्योतिवासी विश्वाहि मायावृत्रावो भद्रादे भुजन्हेराद्रस्तु स्वाहा शुक्लंते अन्यद्वंते अन्यद्विजरूपे हनि ज्योतिवासी विश्वाहि मायावृत्रावो भद्रादे भुजन्हेराद्रस्तु स्वाहा इंद्राणी माधुराजपत्नी महमश्रो नह्यस्यावरञ्जनधरदावरदेवर स्वाहा इंद्रं मरुत्वयवाहिनोम इधाजार्यादे पुष्कस्या तव प्रणीति दोषोर्जन्मन्नावार्णकमयस्व यज्ञा स्वाहा सेजमानस्य देवता प्रत्यदेवता सहित शुक्रग्रहानुकूलता फलसिद्धिरस्तु शनेश्चराय नमः ओम समगिरक्षिवत् शक्तिवत्यस्मि चन्नस्तपदसूर्यः संवादो वार्तरवा पश्चिम स्वाहा शनेश्चराय नमः समगिरक्षिवत् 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 चन्नस्तपदसूर्यः संवादो वार्तरवा पश्चिम स्वाहा शनेश्चराय नमः चन्नस्तपदसूर्यः संवादो वार्तरवा पश्चिम स्वाहा शनेश्चराय नमः चन्नस्तपदसूर्यः संवादो वार्तरवा पश्चिम स्वाहा क्षमाग्निभिः चन्नस्तपदसूर्यः संवादो वार्तरवा पश्चिम स्वाहा शनेश्चराय नमः मदावरेणत्वरेतान् जिन्या विश्वा जातार्वरिता बभूव यत्कामात्रेण नमस्तन्नोऽस्तु वैकस्यामरयोरीणां स्वाहा इमाय सोमगोचरतो इमाय ज्योता हविः इमगोह यज्ञो गच्छत्यग्निदूतो आनङ्कृत स्वाहा शनेश्चरग्रहानुकूलता फलसिद्धिरस्तु राहवे नमः कया नक्षत्राभवदुदे सदा वृतसखा कया हृदयावदा स्वाहा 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 सदा वृतसखा कया हृदयावदा स्वाहा आयंगो कृष्णलग्नमेजनं मादरं पुनः इदरं च प्रियं सुस्वाहा नमो अस्तु सर्पेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यः सर्पेभ्यो नमः स्वाहा देवता प्रत्यदेवता सहित राहुग्रहानुकूलता फलसिद्धिरस्तु केतवे नमः
केतुं गृह्णन् केतवे वैश्वामर्या वैशदे समुद्रजागिधा स्वाहा केतुग्रहाय तन्नो मम केरं गृह्णन् केतवे वैश्वामर्या वैशदे समुद्रजागिधा स्वाहा केतवे तन्नो मम केरं गृह्णन् केतवे वैश्वामर्या वैशदे समुद्रजागिधा स्वाहा केतवे तन्नो मम केरं गृह्णन् केतवे वैश्वामर्या वैशदे समुद्रजागिधा स्वाहा केतवे तन्नो मम केरं गृह्णन् केतवे वैश्वामर्या वैशदे समुद्रजागिधा स्वाहा केतवे तन्नो मम केरं गृह्णन् केतवे वैश्वामर्या वैशदे समुद्रजागिधा स्वाहा केतवे तन्नो मम केरं गृह्णन् केतवे वैश्वामर्या वैशदे समुद्रजागिधा स्वाहा केतवे तन्नो मम केरं गृह्णन् केतवे वैश्वामर्या वैशदे समुद्रजागिधा स्वाहा केतवे तन्नो मम केरं गृह्णन् केतवे वैश्वामर्या वैशदे समुद्रजागिधा स्वाहा केतवे तन्नो मम ब्रह्मदेवानां परमेश्वरीणां सर्वप्राणां वैश्वामृगाणां स्केना वृद्धानां विश्वनिर्भराणां कुंसाम पवित्रमच्चेद्रे भन् स्वाहा ब्रह्माण्डमिदन्नो मम सचित्र चित्रं चित्रयन्तमस्मरित्र क्षत्र चित्रतं योधा चन्द्रं रयिं पुरवीरं भ्रान्तं चन्द्रदत्तां योरेर्वस्व स्वाहा मम सेजमानस्य देवता प्रत्यदेवता सहित केतुगणानुकूलिता फलसिद्धिरस्तु आदित्याय च सोमाय मंगलाय बुधाय च गुरु शुक्र शनिभ्यश्च राहवे केतवे नमः आदित्याय सोमाय मंगलाय बुधाय च गुरु शुक्र शनिभ्यश्च राहवे केतवे नमः ओम आदित्याय च सोमाय मंगलाय बुधाय च गुरु शुक्र शनिभ्यश्च राहवे केतवे नमो नमः स्वाहा असेजमानस्य आदिदेवता प्रत्यदेवतादीनां आदित्यादीनां नवानां ग्रहाणाम् अत्यन्तानुकूलिता फलसिद्धिरस्तु सुदर्शनाय नमः श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रेन्द्र तन्त्र औषधस्त्रशस्त्राणि संहृतं मोजय मोजया भगवते महादुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्यो वनकराय फट् ब्रह्मणे परञ्ज्योतिषे सहस्रारं फट् विद्महे महाज्वालाय धीमहि अन्नश्चक्र प्रचोदयात् स्वाहा राजाय तन्नो ओम श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रेन्द्र तन्त्र औषधस्त्रशस्त्राणि संहृतं मोजय मोजया भगवते महादुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्यो वनकराय फट् ब्रह्मणे परञ्ज्योतिषे सहस्रारं फट् विद्महे महाज्वालाय धीमहि अन्नश्चक्र प्रचोदयात् स्वाहा राजाय तन्नो ओम श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने मन्त्रेन्द्र तन्त्र औषधस्त्रशस्त्राणि संहृतं मोजय मोजया भगवते महादुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्यो वनकराय फट् ब्रह्मणे परञ्ज्योतिषे सहस्रारं फट् विद्महे महाज्वालाय धीमहि अन्नश्चक्र प्रचोदयात् स्वाहा राजाय तन्नो ओम श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने मन्त्रेन्द्र तन्त्र औषधस्त्रशस्त्राणि संहृतं मोजय मोजया भगवते महादुदर्शनाय ज्वालापरिताय सर्वदिक्यो वनकराय फट् ब्रह्मणे परञ्ज्योतिषे सहस्रारं फट् विद्महे महाज्वालाय धीमहि अन्नश्चक्र प्रचोदयात् स्वाहा राजाय तन्नो ओम श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने मन्त्रेन्द्र तन्त्र औषधस्त्रशस्त्राणि संहृतं मोजय मोजया भगवते महादुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्यो वनकराय फट् ब्रह्मणे परञ्ज्योतिषे सहस्रारं फट् विद्महे महाज्वालाय धीमहि अन्नश्चक्र प्रचोदयात् स्वाहा राजाय तन्नो ओम श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने मन्त्रेन्द्र तन्त्र औषधस्त्रशस्त्राणि संहृतं मोजय मोजया भगवते महादुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्यो वनकराय फट् ब्रह्मणे परञ्ज्योतिषे सहस्रारं फट् विद्महे महाज्वालाय धीमहि अन्नश्चक्र प्रचोदयात् स्वाहा राजाय तन्नो ओम श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने मन्त्रेन्द्र तन्त्र औषधस्त्रशस्त्राणि संहृतं मोजय मोजया भगवते महादुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्यो वनकराय फट् ब्रह्मणे परञ्ज्योतिषे सहस्रारं फट् विद्महे महाज्वालाय धीमहि अन्नश्चक्र प्रचोदयात् स्वाहा राजाय तन्नो ओम श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने मन्त्रयन्त्र तन्त्र औषधस्त्रशस्त्राणि संहृतं मोजय मोजया भगवते महादुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्यो वनकराय फट् ब्रह्मणे परञ्ज्योतिषे सहस्रारं फट् विद्महे महाज्वालाय धीमहि अन्नश्चक्र प्रचोदयात् स्वाहा राजाय तन्नो ओम लक्ष्मी नृसिंहाय
ఓం క్షరం గ్రవీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుమిత్రనమామ్యహం వజ్రనఖాయ విద్మహే దీక్షితకృష్ణాయ ధీమహి నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ తన్నమః ఓం క్షరం గ్రవీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుమిత్రనమామ్యహం వజ్రనఖాయ విద్మహే దీక్షితకృష్ణాయ ధీమహి నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ తన్నమః ఓం క్షరం గ్రవీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుమిత్రనమామ్యహం వజ్రనఖాయ విద్మహే దీక్షితకృష్ణాయ ధీమహి నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ తన్నమః ఓం క్షరం గ్రవీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుమిత్రనమామ్యహం వజ్రనఖాయ విద్మహే దీక్షితకృష్ణాయ ధీమహి నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ తన్నమః ఓం క్షరం గ్రవీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుమిత్రనమామ్యహం వజ్రనఖాయ విద్మహే దీక్షితకృష్ణాయ ధీమహి నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ తన్నమః ఓం క్షరం గ్రవీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుమిత్రనమామ్యహం వజ్రనఖాయ విద్మహే దీక్షితకృష్ణాయ ధీమహి నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ తన్నమః ఓం క్షరం గ్రవీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుమిత్రనమామ్యహం వజ్రనఖాయ విద్మహే దీక్షితకృష్ణాయ ధీమహి నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ తన్నమః ఓం క్షరం గ్రవీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుమిత్రనమామ్యహం వజ్రనఖాయ విద్మహే దీక్షితకృష్ణాయ ధీమహి తన్నో నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ తన్నమః ఓం క్షరం గ్రవీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుమిత్రనమామ్యహం వజ్రనఖాయ విద్మహే దీక్షితకృష్ణాయ ధీమహి నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ తన్నమః ఏతేషాం భక్తానాం సహ కుటుంబానాం సుదర్శన నారసింహ పరిపూర్ణ అనుగ్రహ కటాక్ష సిద్ధిరస్తు తథాస్తు కుబేరాయ నమః ధన్వనాగ సోమో ధైర్యం సోమోర్వంత మాటకం సోమో వీరంగర్ మండింద్రాదు సాధన్యం విరత్యకుం భయం విదుశ్రవణ అయ్యోదదాయ తస్మై రాజాయ విద్మహే వైశ్రవణాయ ధీమహి తన్న కుబేర ప్రచోదయాత్ స్వాహా కుబేరాయ తన్నమః సోమో ధైర్యం సోమోర్వంత మాటకం సోమో వీరంగర్ మండింద్రాదు సాధన్యం విరత్యకుం భయం విదుశ్రవణ అయ్యోదదాయ తస్మై రాజాయ విద్మహే వైశ్రవణాయ ధీమహి తన్న కుబేర ప్రచోదయాత్ స్వాహా కుబేరాయ తన్నమః సోమో ధైర్యం సోమోర్వంత మాటకం సోమో వీరంగర్ మండింద్రాదు సాధన్యం విరత్యకుం భయం విదుశ్రవణ అయ్యోదదాయ తస్మై రాజాయ విద్మహే వైశ్రవణాయ ధీమహి తన్న కుబేర ప్రచోదయాత్ స్వాహా కుబేరాయ తన్నమః సోమో ధైర్యం సోమోర్వంత మాటకం సోమో వీరంగర్ మండింద్రాదు సాధన్యం విరత్యకుం భయం విదుశ్రవణ అయ్యోదదాయ తస్మై విద్మహే వైశ్రవణాయ ధీమహి తన్న కుబేర ప్రచోదయాత్ స్వాహా కుబేరాయ తన్నమః సోమో ధైర్యం సోమోర్వంత మాటకం సోమో వీరంగర్ మండింద్రాదు సాధన్యం విరత్యకుం భయం విదుశ్రవణ అయ్యోదదాయ తస్మై రాజాయ విద్మహే వైశ్రవణాయ ధీమహి తన్న కుబేర ప్రచోదయాత్ స్వాహా కుబేరాయ తన్నమః సోమో ధైర్యం సోమోర్వంత మాటకం సోమో వీరంగర్ మండింద్రాదు సాధన్యం విరత్యకుం భయం విదుశ్రవణ అయ్యోదదాయ తస్మై రాజాయ విద్మహే వైశ్రవణాయ ధీమహి తన్న కుబేర ప్రచోదయాత్ స్వాహా కుబేరాయ తన్నమః సోమో ధైర్యం సోమోర్వంత మాటకం సోమో వీరంగర్ మండింద్రాదు సాధన్యం విరత్యకుం భయం విదుశ్రవణ అయ్యోదదాయ తస్మై రాజాయ విద్మహే వైశ్రవణాయ ధీమహి తన్న కుబేర ప్రచోదయాత్ స్వాహా కుబేరాయ తన్నమః సోమో ధైర్యం సోమోర్వంత మాటకం సోమో వీరంగర్ మండింద్రాదు సాధన్యం విరత్యకుం భయం విదుశ్రవణ అయ్యోదదాయ తస్మై రాజాయ విద్మహే వైశ్రవణాయ ధీమహి తన్న కుబేర ప్రచోదయాత్ స్వాహా కుబేరాయ తన్నమః సోమో ధైర్యం సోమోర్వంత మాటకం సోమో వీరంగర్ మండింద్రాదు సాధన్యం విరత్యకుం భయం విదుశ్రవణ అయ్యోదదాయ తస్మై రాజాయ విద్మహే వైశ్రవణాయ ధీమహి తన్న కుబేర ప్రచోదయాత్ స్వాహా కుబేరాయ తన్నమః మహాదేవ్యే మహాలక్ష్మీ నమః महादेव्यै विद्महे विष्णुपत्न्यै च देवहि तन्नो लक्ष्मी प्रचोदयात् ఓం శ్రీం శ్రీ నమః స్వాహా మహాలక్ష్మ్యాయ నమః महादेव्यै विद्महे विष्णुपत्न्यै च देवहि तन्नो लक्ष्मी प्रचोदयात् ఓం శ్రీం శ్రీ నమః స్వాహా మహాలక్ష్మ్యాయ నమః महादेव्यै विद्महे विष्णुपत्न्यै च देवहि तन्नो लक्ष्मी ఓం प्रचोदयात् శ్రీం శ్రీ నమః స్వాహా మహాలక్ష్మ్యాయ నమః महादेव्यै विद्महे विष्णुपत्न्यै च देवहि तन्नो लक्ष्मी प्रचोदयात् ఓం శ్రీం శ్రీ నమః స్వాహా మహాలక్ష్మ్యాయ నమః महादेव्यै विद्महे विष्णुपत्न्यै च देवहि तन्नो लक्ष्मी प्रचोदयात् ఓం శ్రీం శ్రీ నమః స్వాహా మహాలక్ష్మ్యాయ నమః महादेव्यै विद्महे विष्णुपत्न्यै च देवहि तन्नो लक्ष्मी प्रचोदयात् ఓం శ్రీ నమః స్వాహా మహాలక్ష్మ్యాయ నమః महादेव्यै विद्महे विष्णुपत्न्यै च देवहि तन्नो लक्ष्मी प्रचोदयात् శ్రీ నమః స్వాహా మహాలక్ష్మ్యాయ నమః महादेव्यै विद्महे विष्णुपत्न्यै च देवहि तन्नो लक्ष्मी प्रचोदयात् ఓం శ్రీ నమః స్వాహా మహాలక్ష్మ్యాయ నమః महादेव्यै विद्महे विष्णुपत्न्यै च देवहि तन्नो लक्ष्मी प्रचोदयात् ఓం శ్రీం శ్రీ నమః स्वाहा స్వాహా लक्ष्म्याय नमः అత్యేజమానస్య కుటుంబానాం లక్ష్మీ కుబేరానుగ్రహేణ ధన కనక వస్తు వాహన యోగ్యతా పదే పదే అభివృద్ధిరస్తు तथास्तु ధన్వంతరయే నమః ధన్వనాగ धन्मनागाधन्मनादिन्द्रिय धन्मनादिव्रा समदोरियम धनशत्रुर्वकामङ्गलो धन्मनादर्वः पुरुषोरियम वासुदेवायुधे वैद्य राजागिरिमे तन्नो धन्वन्तरि प्रचोदयात् स्वाहा ధన్వంతరి మహావిష్ణవే నమః धन्मनागाधन्मनादिन्द्रिय धन्मनादिव्रा समदोरियम धनशत्रुर्वकामङ्गलो धन्मनादर्वः पुरुषोरियम విద్మహే వైద్య రాజాయ ధీమహి తన్నో ధన్వంతరి
प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे नमः धन्वनागा धन्वराजन्देव धन्वनादेवरा समदारेम धनश्चत्रार्वकामङ्गणो धन्वनादर्वाः प्रतिषादेम देवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे नमः धन्वनागा धन्वराजन्देव धन्वनादेवरा समदारेम धनश्चत्रार्वकामङ्गणो धन्वनादर्वाः प्रतिषादेम देवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे नमः धन्वनागा धन्वराजन्देव धन्वनादेवरा समदारेम धनश्चत्रार्वकामङ्गणो धन्वनादर्वाः प्रतिषादेम देवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे नमः धन्वनागा धन्वराजन्देव धन्वनादेवरा समदारेम धनश्चत्रार्वकामङ्गणो धन्वनादर्वाः प्रतिषादेम देवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे नमः धन्वनागा धन्वराजन्देव धन्वनादेवरा समदारेम धनश्चत्रार्वकामङ्गणो धन्वनादर्वाः प्रतिषादेम देवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे नमः धन्वनागा धन्वराजन्देव धन्वनादेवरा समदारेम धनश्चत्रार्वकामङ्गणो धन्वनादर्वाः प्रतिषादेम देवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे नमः धन्वनागा धन्वराजन्देव धन्वनादेवरा समदारेम धनश्चत्रार्वकामङ्गणो धन्वनादर्वाः प्रतिषादेम देवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे नमः धन्वनागा धन्वराजन्देव धन्वनादेवरा समदारेम धनश्चत्रार्वकामङ्गणो धन्वनादर्वाः प्रतिषादेम देवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे नमः एतेषां भक्तानां सह कुटुम्बानां धन्वन्तरि महाविष्णुनुग्रहेण शरीरे आरोग्य दृढगात्रता सिद्धिरस्तु ओम हव्यवाहववादजाहं तक्षोहनं प्रतनाह विष्णुं ज्योतिष्मन्तन्तेऽग्निरम्बरन्धिं अग्नेऽग्रस्विष्टप्रथमाहुवेमों सृष्टमग्ने अभिदत्प्रणाहि विश्वावेदप्रतनाविश्या गुरुन्नः पन्थां प्रतन्विवाहि ज्योतिष्मध्ये चतुर्न्नाह विश्वाहा अग्नये सृष्टप्रतये मम भूस्वाहा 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 सूर्याय नमः भूर्भुवस्वाहा प्रजापतये नमः पूर्वोक्तमंगल विशेषण विशिष्टाय मदा शंकर प्रकाराण्य होमे मध्ये संभावित मंत्र तंत्र विधि विपर्याप्त न्यूना दोष सकल दोष प्रायश्चितार्थं सकल लोप प्रायश्चितार्थे तिलहरण होमं करिष्यामि शन्नो मित्रस्य वरुणः शन्नो भवत्पर्यमा शन्नगिन्द्रो बृहस्पतिः शन्नो विष्णुर्क्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवदु तद्भक्तारमवदु अवदु माम् अवदु भक्तारम् ओम शान्ति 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 स्वाहा भद्रकर्णे विष्णुयामदेवाः भद्रं पश्येमाप्तिभिरेणत्राः श्रीरङ्गये सुष्टुवागं दत्तनभिः श्यामदेवैरङ्गिरायुः तस्य रवीन्द्रो वृद्धश्रवाः तस्य नः पूजा विष्णुवेदाः तस्य नस्तारिष्टनेमिः तस्य नवरात्मदत्तदारु ओम शान्ति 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 स्वाहा सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधेतमस्तुमाविद्विषावहै ओम शान्ति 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 स्वाहा कार्ययज्ञाय कार्ययज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिकालुभेषं शन्नोऽस्तुद्वपरे शञ्चतुष्परे ओम शान्ति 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 स्वाहा शन्नो मित्रश्चं वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुर्क्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं प्रथमवादिशं सत्यमवादिशं तन्मामावेद तद्भक्तारमावेद आवेन्माम् आवेद भक्तारम् ओम शान्ति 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 स्वाहा प्रजापतये नमः होम संपूर्णार्थे पूर्णाहुतिं घोषयामि कृतेन द्वारद्वारमार्जं पूरयित्वा एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्टौ नव दश एकादश द्वादश ओम सप्तमे अग्ने समिधः सप्त जिह्वा सप्त ऋषयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा इदन्ति सप्तयो निरावृणस्व घृतेन स्वाहा अग्नये सप्तहोत्र इदं मम ओम पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति
अधो यं वे पूर्णाहुतिः अस्यामेव प्रतिष्ठति स्वाहा उदोर्धारां जुहोर्मेधाराधितिवा एषा हुयते घृतस्य वा एन मेधाधारामुष्मिन् लोके ब्रह्ममानोपतिष्ठता आज्ये जुहोर्दे जोवा आज्यन्ते जोदोर्धारादे देवात्मेदे रोपरुन्धे लोकामावेव दोर्धारा कामानेवावरुन्धे विष्णुभ्यां लक्ष्मीं सिंहाय तन्नो मम स्वाहा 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 सर्वोपचारार्थे आज स्वाहा ब्रह्मणे स्वाहा मोक्ष परिशिच्य पराय कवचायं अभिमन्त्र्या देवसविदप्रासा ध्यानवहोमाक्रियादिषु न्यूनं सम्पूर्णतां याजव्यापञ्चर्वचनं मन्त्रहीनं क्रियाहीनं भक्तिहीनं पुदाशना यद्धुनन्दमया देवा परिपूर्णन्दस्ते प्रायश्चित्तानि शेषाणि तमःकर्मात्मकान्वि यानि तेषां शेषाणां कृष्णानुस्मरणं बलम् स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलं आयुष्यं तेजः आरोग्यं देहि मे अव्यवाहन श्रियं देहि मे अव्यवाहन ओम नम इति मी गौतम मी పేరు చెప్పి నమస్కారం చేస్తున్నాను आयन वाचाम से नारायणाय सभ्यं सर्वं श्री कृष्णार्पणमस्तु वासुदेवाय तत्सत् ब्रह्मार्पणमस्तु ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अनोद्राय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः नारिकेलगण्डद्वयान् निवेदयामि स्वाहा स्वाहा ओम पर्याप्तानंतराय सर्वस्वमोदिनात्मवत्तमहत्भवति सर्वस्यापि सर्वस्य नित्ये सर्वमेव तेनात्मनि सर्वं जयते ईशानां जगतोऽस्य गणपते विश्वपरां प्रेयते तद्भक्षसरनित्यभासर्विकां तस्यास्ति संवर्धिनीं पद्मालङ्कृतपाणिवल्लभयुगां पद्मासनस्तां श्रियं वात्सल्यादिगुणाश्वरां भगवतीं वन्दे जगन्मातरम् आनन्दगर्भोर्मङ्गल नीराजनं नीराजनान्तधातुरी सभ्य रक्षां धारयामि नमस्करोमि जयींदिरारमण गोविंद गोविंद एडुकोंडलवाड वेंकटरमण गोविंद गोविंद
ओम यज्ञेन यज्ञमेन्द्र देवः दान धर्मान् प्रमाण्य सन्देहनाक महिमान संधे यत्र पूर्वे साध्या सुन्दरम आवाहि लक्ष्मी नारायणाभ्य नमः यथास्थानं प्रवेशयामि ओम आयुर्दाग्ने हविषो जुषाना घृत प्रतीक घृतयो निरेधि घृतं पीत्वा मधुजारगव्यं विदेव पुत्रमभिरक्तदादिवम् श्रियमेवावरुन्धे शीते वाते पुनन्निवेत्याः क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे नवो नवो भवति जायमानोऽह्नां केतुर्षसामेत्यग्रे भागं देवेभ्यो विदधाध्यायन्त चन्द्रमास्तिरति दीर्घमायुः श्रीमन्तस्वमायुष्यमारोग्यमाविधात् शोभामानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः शतमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति यजमानस्य मनोवाञ्छा प्रसिद्ध्यर्थो यजमानस्य इष्टदेवता कुलदेवता सम्पूर्ण अनुग्रह प्रसादित्यर्थो यजमानस्य प्रसन्न वेंकटेश्वर स्वामी संपूर्ण अनुग्रह प्रसाद अस्य यजमानस्य वंशाभिवृद्धिरस्तु। तथास्तु।